ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्यासम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ तपोभिक्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधोऽभिधीयते। अंतिम श्लोकद्वयस्य उच्चारणम्। प्रकाशोऽर्कस्य तोयस्य प्रकाशोऽर्कस्य यस्य तोयस्य शैत्यमग्निर्यथोष्णता शैत्यमग्निर्यथोष्णता स्वभावः सच्चिदानन्द स्वभावसच्चिदानन्द नित्यनिर्मलतात्मनः नित्यनिर्मलतात्मनः आत्मनः सच्चिदंशश्च आत्मनः सच्चिदंशश्च बुद्धिर्वृत्तिरिति द्वयम् बुद्धिर्वृत्तिरिति द्वयम् संयोज्य चाविवेकेन संयोज्याविवेकेन जानामीति प्रवर्तते। जानामीति प्रवर्तते। अस्माभिः पूर्वं दृष्टम् आत्मनः स्वरूपं नित्यनिर्मलस्वरूपमस्ति। नित्यनिर्मलता इत्युक्ते निर्विकारता, अर्थात आत्मा संपूर्णतः निर्विकारः अस्ति। आत्मनि किंचिदपि विकारः न संभवति। अहं जानामि, अहं करोमि अथवा अहं ब्राह्मणः, अहं क्षत्रियः इत्यादि रूपेण यः अभिमानः अस्ति सः वस्तुतः आत्मनि आरोपणमेव अस्ति। अतः अनात्मनः आत्मनि अध्यासः इति उच्यते।
आत्म अनात्मनोः द्वयोः अध्यासकारणादेव एवं व्यवहारः संभवति। ज्ञानस्य विषयपरिवर्तनेन सह ज्ञातृत्वरूपे अपि परिवर्तनं भवति, तदपि अध्यारोपणात् एव। ज्ञानस्य विषयपरिवर्तनेन सह इत्युक्ते यदा अहं वस्तु पश्यामि तदा अहं द्रष्टा, तदा द्रष्टृत्वेन दर्शनरूपक्रिया विषयदर्शनं, तस्य विषयस्य ज्ञानं भवति। अतः तस्य विषयस्य अहं ज्ञाता, अहं द्रष्टा, अहं ज्ञाता, अहं चिन्तयिता, एवं भिन्न भिन्न रूपेण तत्र परिवर्तनं संभवति। तस्य परिवर्तनस्य कारणं किमस्ति? ज्ञानस्य विषयपरिवर्तनं भवति, क्रियापरिवर्तनं भवति, गुणपरिवर्तनम् इत्यादिकं भवति। तदा गुणरूपज्ञानस्य परिवर्तनं ज्ञानपरिवर्तनमेव इति उच्यते। भिन्न भिन्न पदार्थैः सह अस्माकं क्रियाद्वारा सम्बन्धः भवति, विषयद्वारा सम्बन्धः भवति। तस्मात् कारणात् तस्य आरोपणम् अस्माभिः अस्मदुपरि क्रियते। अतः ज्ञानस्य विषयपरिवर्तनेन सह ज्ञातृत्वरूपे अपि परिवर्तनं भवति, तदपि अध्यारोपणमेव अस्ति। उदाहरणम् अस्माभिः दृष्टं, तथापि सरलम् उदाहरणं चेत् यथा घटज्ञानमस्ति तर्हि अहं घटज्ञः, पटज्ञानमस्ति तर्हि पटज्ञः, इतिहासस्य ज्ञानमस्ति इतिहासज्ञः, गणितस्य ज्ञानमस्ति गणितज्ञः, अर्थात् गणितज्ञः, पटज्ञः, घटज्ञः इत्यादि रूपेण यत् ज्ञानं संभवति तस्य कारणं किमस्ति? घटरूपविषयपरिवर्तनेन सह अत्र ज्ञानरूपपरिवर्तनं यदभवत् तद् वस्तुतः आरोपणमस्ति। अन्यथा ज्ञानस्वरूपता तु मम निरन्तरमेव अस्ति। तथैव कर्तृत्वादिरोपः अपि भवति, आरोपः भवति। अहं कर्ता, अहं भोक्ता, अहं गन्ता इत्यादि रूपेण। एवं विषयपरिवर्तनेन सहैव आत्मा अपि, अर्थात आत्मनि आरोपणं भवति, न तु आत्मनि परिवर्तनम् अस्ति। आत्मा तु सदा सर्वदा नित्यनिर्मलः एव अस्ति। एवं चेत् व्यवहारदृष्ट्या यदा एवम् अस्माभिः अनुभूयते तदा पुनः अस्माकं संशयः भवति, यदि आत्मा नित्यः अस्ति, नित्यनिर्मलः अस्ति, निर्विकारी अस्ति, एवं चेत् अहं जानामि, अहं करोमि इत्यादि रूपेण कर्तृत्व भोक्तृत्व रूप विकाराः कुतः संभवन्ति, कथम् आगच्छन्ति इति समाधानाय अग्रिमश्लोकः उच्यते। अग्रिमश्लोकस्य उच्चारणं कुर्मः। आत्मनो विक्रिया नास्ति, बुद्धेर्बोधो न जात्विति, जीवः सर्वमलं ज्ञात्वा ज्ञाता दृष्टेति मुह्यति। आत्मनः विक्रिया नास्ति, बुद्धेः बोधः न जातु इति, जीवः सर्वम् अलं ज्ञात्वा ज्ञाता द्रष्टा इति मुह्यति। आत्मनः विक्रिया नास्ति। अन्वयक्रमः आत्मनः विक्रिया नास्ति, न जातु बुद्धेः बोधः इति, जीवः अलं सर्वं ज्ञात्वा ज्ञाता द्रष्टा इति मुह्यति।
अन्वयः अन्वय अनुसारम् एकैकस्य शब्दस्य अर्थम् एकवारं पश्यामः। आत्मनः आत्मनः षष्ठ्यन्तमस्ति। आत्मनः आत्मस्वरूपस्य। विक्रिया विक्रिया नाम विकारः प्रथमान्तमस्ति। विक्रिया विकारः नास्ति न अस्ति अर्थात न वर्तते। न जातु न च अर्थात न कदाचिदपि। बुद्धेः बुद्धेः नाम अंतःकरणस्य। बोधः अर्थात ज्ञानम। इति इति अर्थात बुद्धि ही स्वयं जड़त्वेन सति तस्यां सामर्थ्यं न संभवति एतदर्थम इति। इति हेतोः हेतु हेतु रूपेण अत्र इति शब्दस्य प्रयोगः अस्ति। जीवः इत्युक्ते जीवात्मा। अलम अलम इत्युक्ते परिच्छिन्नं पर्याप्तं। सर्वम इत्युक्ते संपूर्णं। ज्ञात्वा ज्ञात्वा अर्थात अवगत्य। ज्ञाता ज्ञाता अर्थात यह तज्जानाति इति। दृष्टा अर्थात दर्शन क्रियायाः कर्ता। इति इति इत्युक्ते इत्थम एवं प्रकारेण मुह्यते मोहम आपतति इत्यर्थः। आत्मा इदानीम् अर्थं पश्यामः। आत्मा आत्मनः विक्रिया नास्ति इति अर्थः। विक्रिया इत्युक्ते विकारः। इदानीं द्रष्टव्यं किमस्ति। आत्मा स्वभावतः विकारशून्यः अस्ति। अतः आत्मस्वरूपस्य कथनसमये सर्वदा उच्यते अविक्रियः निर्विकारी अरूपः निर्गुणः अक्रियः। अर्थात आत्मस्वरूपे न तो क्रिया अस्ति न च विकारः अस्ति न गुणाः सन्ति। अर्थात द्रव्य गुण जाति क्रिया संबंधः यदा संबंधः इत्यादिकं यदि भवति तर्हि तस्मिन् विकारः संभवति। आत्मनः तु द्रव्य गुण जाति क्रियादि सह कुत्रापि संबंधः अथवा संबंधोपि न संभवति। अतः आत्मनि आत्मा तो स्वयं असंगः अरूपः निर्गुणः निर्विकारः। यदि निर्गुणः अस्ति चेत् विकारः संभवति। गुणः नास्ति चेत् विकारः न संभवति। क्रिया अस्ति चेत् विकारः संभवति। अक्रियः आत्मस्वरूपः अतः विकारः न संभवति। आत्मा स्वभावतः कथमस्ति स्वरूपतः कथमस्ति निर्विकारः अस्ति। अतः एतावता एतस्मिन् विषये बहुवारं चर्चितम्। आत्मनि कथमपि विकारः न संभवति इत्यर्थः। आत्मनः तु विक्रिया नास्ति। बुद्धेः बोधः बुद्धेः बोधः अर्थात् ज्ञानं न जातु बुद्धेः बोधः इति। बुद्धि स्वयं जडमस्ति। जडस्य बोधः कथं संभवति। घटः जडमस्ति। घटः एवं वक्तुं शक्नोति अहं घटः अस्मि मां किञ्चित् प्रेम्णा स्वीकरोतु। घटः एवं कदापि वदति अहं पश्यामि भवन्तः किं कुर्वन्ति इति अहं सर्वं पश्यामि इति घटः वक्तुं शक्नोति न शक्नोति। यतः घटः तु जडः। जड़ पदार्थस्य स्वस्य अपि बोधः नास्ति अन्यस्य बोधः कथं संभवति। अतः ज्ञानं तु चैतन्यद्वारा एव संभवति। यद्यपि घटे
ब्रह्म अस्ति। यतः ब्रह्म तु चैतन्यं तु सर्वव्यापकमस्ति, सर्वत्र अस्ति। घटे अस्ति, घटात् बहिरपि अस्ति, अस्मासु अस्ति, सर्वत्र अस्ति। परन्तु ज्ञानवृत्तिनिमित्तं, बोधवृत्तिनिमित्तं अंतःकरणस्य आवश्यकता भवति अन्यत् बोधनाय। चैतन्यस्य स्वात्मनः बोधाय अंतःकरणस्य आवश्यकता नास्ति। अहं ब्रह्मास्मि इति अहं यदि अनात्मनि स्थित्वा व्यवहारं करोमि तदा अहं कः इति प्रश्नः भवति। अहं यदि स्वात्मनि स्थित्वा एव भवामि तर्हि आत्मनि तु व्यवहारः नास्ति, अतः मयि व्यवहारोऽपि नास्ति। व्यवहारः अस्ति चेत् प्रश्नाः उद्भवन्ति, व्यवहारः एव नास्ति चेत् प्रश्नाः न सम्भवन्ति। अतः अहं ब्रह्म, ब्रह्म इति यत् आत्मतत्त्वमस्ति तत् अद्वयम् आत्मस्वरूपमस्ति। अतः तस्य ज्ञानार्थं सः स्वयं बोधस्वरूपः अस्ति, बोधात्मकः अस्ति। अर्थात् सत्स्वरूपः, चित्स्वरूपः, आनन्दस्वरूपः, एतत्त्रयं स्वीकृत्य एव सच्चिदानन्दः इति उच्यते। परन्तु तथापि सर्वत्र विद्यमानमस्ति चेदपि अभिव्यक्तिः तु अंतःकरणद्वारा एव संभवति। चैतन्यस्य अभिव्यक्तिः सर्वत्र चैतन्यम् अस्ति चेदपि वृक्षे जीवः अस्ति इति वृक्षे जीवत्व अभिव्यक्तिः संभवति, यतः वृक्षे अपि अंतःकरणम् अस्ति। अंतःकरणं चेदेव तत्र अस्माभिः अत्र जीवः अस्ति इति वक्तुं शक्यते। जीवः अस्ति इति कथनस्य तात्पर्यमस्ति चैतन्यमस्ति। चैतन्यम् अस्ति इति कथनस्य तात्पर्यमस्ति चेतनः अस्ति। चेतनः अस्ति इति कथनस्य तात्पर्यमेव ब्रह्म अस्ति इत्यर्थः। अतः अन्यत्र अन्यपदार्थेषु सर्वेषु यत्र अंतःकरणं नास्ति तत्र ब्रह्म परमात्मा प्रतिकणं विद्यते एव। परंतु ब्रह्म परमात्मनः एवं बुद्ध्या अवबोधनाय बुद्धेः आवश्यकता भवति। बुद्धिनाम् अंतःकरणम्, अंतःकरणस्य आवश्यकता भवति। एवं चेत अंतःकरणं स्वयं यदा अंतःकरणं बुद्धेः अर्थात बोधाय ज्ञानाय कारणमस्ति। यत्किमपि ज्ञातुम् अवबोद्धुं यदि बुद्धिः कारणमस्ति, अंतःकरणं कारणमस्ति, तर्हि अंतःकरणं चेतनमस्ति वा इति। तदा अंतःकरणं तु चेतनं नास्ति। अंतःकरणे तु चैतन्यस्य अवभासकमस्ति। पूर्वश्लोकेषु अस्माभिः तद्विषये चिन्तितं। पूर्वश्लोके किमागतम्? आत्मनः सच्चित् अंशश्च बुद्धेः वृत्तिः इति द्वयं संयोज्य, अर्थात आत्मनः सदंशः चिदंशः बुद्धेः वृत्तिः, एतद्द्वयं मेलयित्वा एव अहं जानामि, अहं करोमि इत्यादि रूपेण व्यवहारः संभवति। अर्थात अहं जानामि, अहं घटं जानामि, अहं घटज्ञः इति कथनात् पूर्वं किं किं तत्र आवश्यकं भवति? अहम् इति परमात्मतत्त्वमस्ति। तदेव परमात्मतत्त्वं यदि जानामि इति प्रयोगं करोति तर्हि ज्ञातुं घटरूपविषयः आवश्यकः। अतः घटरूपविषयस्य घटज्ञानं भवति, घटज्ञानं भवति, तस्य ज्ञानस्य अहं ज्ञाता भवामि, अतः अहं जानामि इति व्यवहरामि। एवं चेत् घटज्ञानस्य कृते अहम् इति एकः अंशः, तदर्थं किमुक्तं? सच्चिदंशश्च। पुनः बुद्धेः वृत्तिः, अंतःकरणस्य वृत्तिः,
एतद्वयम् अपेक्षितं भवति। वृत्तिः स्वयं जडरूपेण अस्ति, अंतःकरणमपि स्वयं जडरूपेण अस्ति। जडे अंतःकरणे बुद्धौ चेतनता नास्ति चेत बोधः कथं संभवति? बोधः न संभवति। अतः तादात्म्यात् एव अस्माभिः पूर्वं चर्चितं यथा लौहपिण्डः अग्निः द्वयोः संयोगः भवति तदानीं लौहः यः अनुष्णः अस्ति सः उष्णः भवति। लोहः अप्रकाशकः अस्ति प्रकाशकः भवति। लोहः अदाहकः अस्ति दाहकशक्तिं प्राप्नोति दाहकत्वं प्राप्नोति दाहकः भवति। अग्निः आकारः नास्ति लोहस्य आकारं प्राप्नोति गोलाकारः चेत् गोलाकारं प्राप्नोति। अग्नौ भारः नास्ति भारं प्राप्नोति। एवं लौहस्य गुणधर्माः अग्नौ अग्नेः गुणधर्माः लौहे परस्परं यथा आगच्छन्ति तद्वत् आत्मनः गुणधर्माः अंतःकरणे। आत्मनः गुणधर्माः इत्युक्ते आत्मनः प्रकाशरूपता आत्मनः ज्ञानरूपता। एतत् सर्वं कुत्र आगच्छति? अंतःकरणे। अतः अंतःकरणे अपि ज्ञत्वम् आगच्छति ज्ञानरूपता आगच्छति। अंतःकरणे प्रकाशरूपता आगच्छति। अंतःकरणे चिद्रूपता सत्रूपता अर्थात आत्मनः सर्वे धर्माः आगच्छन्ति। तस्मात् अंतःकरणम् एव तत् जानामि इति व्यवहर्तुं शक्नोति। वास्तविकतया तो अंतःकरणे बोधः कथमपि न संभवति। कारणं किम्? अंतःकरणं स्वयं जडमस्ति। अतः बुद्धेः बोधः न जातु बुद्धेः बोधः न जातु बुद्धेः बोधः संभवति इत्यर्थः। बुद्धेः बोधः तु न संभवति कारणं बुद्धिः स्वयं जडम्। आत्मनि विकारः नास्ति तर्हि ज्ञानं कथम् उत्पद्येत्? प्रश्नः अस्ति ज्ञानं कथं संभवति? तादात्म्येन अध्यासेनैव ज्ञानं संभवति। अतः तदर्थम् उच्यते जीवः अलम सर्वं ज्ञात्वा। अलम इत्युक्ते परिच्छिन्न रूपं सर्वमपि संपूर्णं यत्किमपि अस्ति तत्सर्वं ज्ञात्वा अनन्तरम् अहं ज्ञाता अहं द्रष्टा इति मुह्यति। मुह्यति इत्युक्ते मोहमापद्यते। यस्मिन् विषयानां विकाराः न सन्ति तेषां विषयानामेव ज्ञानरूपता अत्र आरोपितं भवति। अहं द्रष्टा इति भवति। सर्वमपि परिच्छिन्नमत्र ज्ञानस्य प्रक्रिया अस्ति। अस्माभिः पूर्वमपि उक्तमासीत् अंतःकरणं जडमस्ति। जडमपि अंतःकरणं चैतन्येन सह यतः अंतःकरणं स्वभावतः शुद्धं भवति सत्वगुण कार्यमस्ति। अंतःकरणस्य उत्पत्तिः पंच सूक्ष्म समष्टि पंचभूतेभ्यः तेषां सत्वगुणेभ्यः अंतःकरणस्य उत्पत्तिः अस्ति। अतः सत्वगुणत्वात् अंतःकरणमपि स्वयं सत्वं शुद्धमस्ति। अतः तस्मिन् शुद्धे अंतःकरणे चैतन्यस्य अवभासनं भवति प्रतिबिंबनं भवति। यथा दर्पणः शुद्धः चेत् तस्मिन् अर्थात दर्पणे यदि मालिन्यं नास्ति शुद्धः अस्ति तर्हि तस्मिन् दर्पणे स्वाभाविकतया दर्पणस्य मुखं यत्र कुत्रापि भवेत् तत्र सर्वस्य अपि पदार्थस्य प्रतिबिंबनं भविष्यति। चैतन्यं तु सर्वत्र अस्ति
दर्पणं तु दर्पणः एकः स्थूलपदार्थः अस्ति, अतः उपरि अधः कर्तुं शक्यते। दर्पणस्य पुरतः अपि स्थूलपदार्थाः सन्ति, तदपि उपरि अधः कर्तुं शक्यते। अथवा उपरि गगनम् अस्ति चेत् दर्पणम् उपरि दर्शयामः, अधः भूमि चेत् दर्पणम् अधः दर्शयामः। दर्पणम् उपरि अधः कर्तुं शक्नुमः, परन्तु किमर्थं? यतः आकाशः उपरि अस्ति, भूमिः अधः अस्ति, अतः। ब्रह्म तु उपरि अधः वामतः दक्षिणतः मध्ये सर्वत्र अस्ति, अतः सर्वत्र अस्ति चेत् दर्पणम् इतस्ततः करणीयं भवति वा? आवश्यकता नास्ति। यत्र कुत्रापि दर्पणः भवेत् प्रतिबिम्बनं भविष्यति एव। परिणामतः अंतःकरणे सदा सर्वदा प्रतिबिंबनं भवति, अतः चिदाभासः सदा सर्वदा भवति। चिदाभास कारणातेव, चैतन्यस्य आभास कारणातेव, प्रतिबिंबन कारणातेव तस्मिन् अंतःकरणे यत् जडमस्ति तदपि चेतनवत् भवति। यथा वस्तुतः जडं जडमेव तिष्ठति, जडं चेतनं न भवति, परन्तु चेतनवत् भवति, यथा तस्मिन् चैतन्यम् आगतम् इति भवति। इदानीं तस्मिन् चैतन्यता यदा आगच्छति तदा तदेव अंतःकरणं प्रमाता प्रमाण प्रमेय व्यवहारं करोति। प्रमाण प्रमेय व्यवहारं करोति इत्युक्ते यथा घटः, घटः प्रमेयः, प्रमातुं योग्यः प्रमेयः, घटः प्रमेयः, प्रमेयः नाम विषयः। अनन्तरं चक्षुः प्रमाणमस्ति, चक्षुद्वारा घटज्ञानं भवति, चक्षुः प्रमाणं। चक्षुः कस्य? मम, अतः अहं प्रमाता। तो प्रमाता चक्षुद्वारा प्रमेयस्य अर्थात प्रमाणद्वारा प्रमेयस्य घटस्य ज्ञानं प्राप्नोति, अतः घट ज्ञानम् अस्ति प्रमा। प्रमा नाम ज्ञानं। प्रमाणः प्रमाणं प्रमाता, यह प्रमाण प्रमेय व्यवहारं करोति सः, परन्तु तदनन्तरं साधनं करणम् इन्द्रियं तदस्ति प्रमाणं। यस्य विषयस्य ज्ञानं भवति तदस्ति प्रमेयं, ज्ञानं यदा भवति तदस्ति प्रमा। अतः प्रमाता प्रमाणं प्रमेयं प्रमा। प्रमाता प्रमाण प्रमेय व्यवहारं करोति इत्युक्ते करणस्य साधनस्य उपयोगं करोति। कुत्र? विषय ज्ञानार्थम्। अत्र अपि अंतःकरणस्य वृत्तिः चक्षुद्वारा विषयदेशं प्रति आगच्छति। अंतःकरणस्य वृत्तेः विषयदेशस्य अर्थात घटस्य यदा संपर्कः संबंधः भवति तदा घटाकाररूपेण अंतःकरणस्य वृत्तिः परिणता भवति। अतः घटाकाररूपेण परिणता अंतःकरणस्य वृत्ति घटस्य ज्ञानं प्राप्नोति, अयं घटः इति। परन्तु तद् ज्ञातुमपि किमस्ति? तस्मिन् घटे विद्यमान चैतन्यं, ब्रह्म चैतन्यं सर्वत्र अस्ति। विद्यमान चैतन्यमेव घटाकार रूपेण इदानीं दृश्यते। घटः स्वयं पदार्थत्वात् मलिनम्, अतः अंतःकरणस्य वृत्तिः घटं यदा व्याप्नोति तदा स्वच्छता आपादनं करोति। यदा स्वच्छता आपादनं करोति अर्थात वृत्तिः तत्र व्याप्य तदाकारं प्राप्नोति, तदा सा वृत्तिः एव तत्र तस्यां वृत्तौ विद्यमानं चैतन्यमस्ति, घटे अपि विद्यमानं चैतन्यमस्ति। अतः वृत्तिस्थ चैतन्यं तत्र व्याप्य यदा शुद्धता आपादनं भवति तस्मिन् समये तत्र विद्यमानं चैतन्यम् एव तदाकारेण दृश्यते। एवं ज्ञानस्य प्रक्रिया अस्ति।
अतः अयं घटः अथवा इदं जलम् अयम् आकाशः अयम् अग्निः अयम् आसन्दः एवं प्रकारेण जनाः व्यवहारं कुर्वन्ति वयं व्यवहारं कुर्मः। एवं एतेन सिद्धं किं भवति यदि अंतःकरणे चैतन्यस्य अवभासनं नास्ति तर्हि अंतःकरणं स्वयं घटस्य ज्ञानं कर्तुं न शक्नोति। अंतःकरणम् अहं घटज्ञः इति वक्तुमपि न शक्नोति। अतः आत्मनि विकारः नास्ति पुनश्च अंतःकरणे सामर्थ्यं नास्ति तद्ज्ञानं कर्तुं। तर्हि तद्ज्ञानं कथं भवति आरोपणद्वारा अध्यासद्वारा आत्मनि अनात्मनि च परस्परं द्वयोः संपर्केण संसर्गेण किं भवति अंतःकरणं व्यवहारं करोति चैतन्यस्य सामर्थ्यं स्वीकृत्य। अतः सर्वमपि अलम सर्वं पर्याप्तं सर्वम् इत्युक्ते परिच्छिन्नं सर्वमपि पदार्थं ज्ञात्वा एकैकं पदार्थम् अनन्तरं किं वदामः वयम् अहं द्रष्टा अहं ज्ञाता इति उक्त्वा मोहमापद्यते इत्युक्ते जगत् दर्शनं करोति जगत् जानाति अहं जगतः ज्ञाता जगत् मम कृते अस्ति जगतः पदार्थाः मम कृते सन्ति एतत् मया ज्ञातव्यम् एतत् ज्ञात्वा एतत् प्राप्तव्यम् एतत् प्राप्य एतत् भोक्तव्यम् एतत् भुक्त्वा सुखम् अनुभोक्तव्यम् इत्येव तस्य कल्पना। अतः तदर्थं सः मोहमापद्यते इत्युक्ते सः मूढः भवति विवेकहीनः भवति। यदि विवेकं करोति तर्हि घटज्ञः इति यदा वदति तदा सः विवेकेन अवगच्छति अंतःकरणं किम् अंतःकरणस्य वृत्तिः का अवभासकं चैतन्यं किम् अहं कः इति सर्वं पृथक् पृथक् यदि सः अवगच्छति तर्हि अवगमनानन्तरं सः एवं न वदति किम् अहं जानामि अहं घटज्ञः अहं पटज्ञः अहं तज्ञः गणितज्ञः इति वक्तुं तस्य आवश्यकता नास्ति। यतः सः किं जानाति एतत् सर्वम् अपि माया कार्यमस्ति अहं तु स्वयं अविक्रियः निर्गुणः निराकारः इति तस्य ज्ञानं भवति। तत् न चिन्तयति तद नास्ति तस्मात् कारणात् सः एवं मूढः अज्ञानी इव व्यवहरति इत्यर्थः। एवं उक्तम्। इदानीं बुद्धौ अंतःकरणे कर्तृत्वं भोक्तृत्वं न संभवति। किमर्थं जडत्वात् जडमस्ति अतः आत्मनि अपि कर्तृत्वं भोक्तृत्वं च न संभवति। किमर्थं निर्विकारत्वात् नित्यनिर्मलत्वात् आत्मा निर्विकारः नित्यनिर्मलः। तथा चेत् कर्तृत्वादिकं तु अनुभूयते एव। तर्हि अनुभूतिः कथं यदि अहम् एवम् अस्मि स्वरूपतः तथापि किमर्थम् एतत् सर्वम् अनुभूयते अनुभवस्य आवश्यकता का अस्ति कथं भवति। अतः तस्य कृते पुनः अधिकं बोधयितुं भगवान् अग्रिमश्लोकं वदति। उच्चारणं कुर्मः। रज्जु सर्पवदात्मानं जीवं ज्ञात्वा भयं वहेत् नाहं जीवः परात्मेति
ज्ञातश्चेन्निर्भयो भवेत्। ज्ञातश्चेन्निर्भयो भवेत्। एक बारम। रज्जु रज्जु सर्पपाणिः जीवं जीवं ज्ञात्वा ज्ञात्वा भयं भयं भवेत् भवेत्। नाहं नाहं भीष्यामि भीष्यामि ज्ञातश्चेत् ज्ञातश्चेन्निर्भयो भवेत्। रज्जु सर्पवत् आत्मानं जीवं ज्ञात्वा भयं वहेत्। न अहं जीवः परात्मा इति ज्ञातः चेत् निर्भयः भवेत्। अन्वयं पश्यामः। रज्जु सर्पवत् आत्मानं जीवं ज्ञात्वा भयं वहेत्। नाहं जीवः अहं परात्मा इति ज्ञातः चेत् निर्भयः भवेत्। सरलमस्ति। एकैकस्य पदस्य अर्थः रज्जु सर्पवत्। रज्जु सर्पवत् वतुप तद्धित प्रयोगे वतुप प्रयोगः क्रियते समानार्थकं सूचयितुम्। अतः रज्जु सर्पवत् अर्थात् यथा रज्जु सर्पः तथा। आत्मानम् आत्मानम् अर्थात् स्वं स्वात्मानं ज्ञात्वा ज्ञात्वा अर्थात् बुद्ध्वा भयं वहेत् अर्थात् भयं आपनोति। न अहं जीवः अहं जीवः न अपितु अहं परात्मा अहं परब्रह्म इति ज्ञातः अवबुद्धः चेत् यदि निर्भयः भयरहितः भवेत् भूयात् इत्यर्थः। अर्थं पश्यामः। रज्जु सर्पवद् आत्मानं जीवं ज्ञात्वा भयं वहेत्। कः अर्थः? रज्जु सर्पः इत्युक्ते किम्? वेदान्ते एषः सर्पः बहु उपयोगी अस्ति। रज्जु अपि बहु उपयोगी अस्ति। तथैव सूक्तिः अपि बहु उपयोगी अस्ति। एतत् आत्मा अनात्म विषये ज्ञापयितुं बहु सरलतया बोधयितुं शक्यते। रज्जु सर्पः इत्युक्ते सामान्यतः अस्माकं सर्वेषाम् अनुभवः अस्ति। क्षीण प्रकाशः अस्ति, सम्यक् प्रकाशः नास्ति, सायंकालस्य वा समयः अस्ति, तदानीं बहूनां पदार्थानां भिन्नरूपेण प्रतीतिः भवति। तत्र अस्माकं भ्रमः भवति। यथा कदाचित् वृक्षस्य कर्तितस्य वृक्षस्य अधस्तनभागः अस्ति, स्थाणुः इति उच्यते भाषायां संस्कृते। स्थाणुः स्थाणुं दृष्ट्वा कदाचित् किं प्रतीयते? कश्चन तत्र स्थितः अस्ति। कः स्यात् इति प्रश्नः भवति। पिशाचः वा भूतः वा इत्यपि भवति। दिने अपि बहुवारं प्रकोष्ठे भवामः, काचः अस्ति प्रकोष्ठे, प्रकोष्ठात् बहिः कश्चन मादृशः इति गच्छति। तस्य वर्णं दृष्ट्वा भिन्नवर्णः इति यदा दृश्यते, सामान्यतः मादृशः दृष्टः अस्ति, परन्तु कदाचित् पीतवर्णं दृष्ट्वापि कोऽपि गच्छति, तर्हि काचकद्वारा दर्शनेन, प्रकोष्ठे स्थित्वा दर्शनेन
पीतवर्णस्य परिवर्तनं भवति, तत्र ऑरेंज वर्णः भवति। अतः मादृशः कोऽपि गच्छति इति सः चिन्तयति, तदपि भ्रमः एव। कश्चन अन्यः एव भिन्नवर्णः परन्तु तथापि दृश्यते। एवं बहुवारं प्रतीतिः भवति भ्रमः। एषा या प्रतीतिः भवति, एषः यः भ्रमः भवति, तो बहुषु सन्दर्भेषु भवति। यथा समुद्रतटे सूक्तिका भवति, तत्र श्वेतवर्णीया भवति, चाकचिक्यं भवति। अस्माकं अनुभवः अस्ति, तत्र आभरणम् इत्यादिकं कारयामः। सूक्तिकायाः यथा वर्णः भवति तथैव रजतस्य वर्णः भवति। रजतम् इत्युक्ते चांदी इत्यादिकम् उच्यते, तद् वैट्। यथा सुवर्णस्य मूल्यं भवति तथैव रजतस्य मूल्यं भवति। तथैव इत्युक्ते तथा तस्यापि महत्त्वम् अस्ति। सुवर्णानन्तरं रजतस्य महत्त्वम् अस्ति। रजतवर्णः यः अस्ति अस्माकम् अनुभूतः वर्णः अस्ति। सुक्तिका अनुभूता नास्ति। कदाचित् कुत्रचित् सुक्तिका दृष्टा, तदा तत्र रजतवर्णस्य आरोपणं भवति। अतः सुक्तिका सुक्तिका इव न प्रतीयते, रजत इव प्रतीयते। तथैव रज्जुः, अंधकारे रज्जुः काचित् पतिता अस्ति, तत्र सर्पः इति अस्माकम् अनुभूतेः विषयः अस्ति। अनुक्षणं रज्जुः यत्र अस्ति तस्य ज्ञानं न भवति, तस्य स्थाने सर्पस्य प्रतीतिः भवति। यदा सर्पस्य प्रतीतिः भवति तदा अयं सर्पः इति ज्ञात्वा अस्माकं पलायनं भवति। अरे रे रे, सर्पः अस्ति, तत्र न गच्छतु, वयं पलायनं कुर्मः। किमर्थं पलायनं कुर्मः? सर्पं दृष्ट्वा भयं भवति। यतः अस्माकं संस्कारः अस्ति, सर्पः दशति चेत् विषं प्रविशति शरीरे, मरणं प्राप्यते इति संस्कार कारणात् सर्पं दृष्ट्वा भयं भवति। इदानीं सर्पं दृष्ट्वा भयम् अभवत्। वस्तुतः तत्र सर्पः अस्ति वा इति नास्ति, तत्र तु रज्जुः अस्ति। कश्चन यः जानाति रज्जुरेव अस्ति, सः आगत्य वदति पश्यतु रज्जुः अस्ति, सर्पः नास्ति, तदा तस्य भयं निर्गच्छति। रज्जुज्ञानेन भयं निर्गच्छति। यावत् कालपर्यन्तं रज्जुज्ञानं नास्ति, सर्पज्ञानम् अस्ति, तावत् कालपर्यन्तं भयम् अस्ति। अतः रज्जुसर्पवत् यथा रज्जुसर्पः अस्ति, रज्ज्वायाः ज्ञानं नास्ति, सर्पस्य प्रतीतिः अस्ति, प्रतीतिः अपि असत्यमेव अस्ति। प्रतीतिः भ्रमः अस्ति, मिथ्या अस्ति, मिथ्या ज्ञानम् अस्ति, मिथ्या ज्ञानद्वारा तस्य भयं भवति। परन्तु यदा सर्पं सः मिथ्या इति अस्ति जानाति, तदा सर्पः मिथ्या इति कारणेन रज्जुः एव सत्यम् इति ज्ञानकारणेन तदा पुनः सर्पस्य प्रतीतिः तत्र न भवति। एतस्मात् कारणात् तस्य भयमपि न भवति। रज्जुसर्पवत् जीवः इति किम्? जीवः इति जीवत्वबोधः। रज्जुसर्पवत् आत्मानं जीवं ज्ञात्वा, यथा आत्मा, यथा रज्जुः सर्पः इति जानाति, तथैव आत्मा जीवः इति जानाति। अतः आत्मानं जीवत्वं
जीवत्वेन यज्जानाति तत्कथं तत्किम् आत्मनः जीवत्वबोधः इत्युक्ते अस्माभिः पूर्वमपि एतस्मिन् विषये चिन्तितमस्ति। जीवः इति कथम् उच्यते? वस्तुतः जीवः इति एकः सङ्घः अस्ति। कथं सङ्घः? सङ्घः इत्युक्ते समूहः। तत्र परमात्मचैतन्यम् इति एकं, लिङ्गदेहः सूक्ष्मशरीरम् इति अपरम्। तस्मिन् सूक्ष्मशरीरे लिङ्गदेहे अन्तःकरणे परमात्मचैतन्यस्य अवभासनं प्रतिबिम्बनम् अर्थात तस्य छाया इति एकम्। एतत्त्रयं मिलित्वा जीवः इति उच्यते। यत् परमात्मचैतन्यमस्ति, परमात्मचैतन्यस्य छाया अवभासनं स्वीकृत्य अंतःकरणे तस्य छाया अस्ति, अंतःकरणं स्वीकृत्य एतत्त्रयं मेलयित्वा अर्थात चैतन्यम् अंतःकरणम् अंतःकरणे चैतन्यस्य छाया प्रतिभासनम् एतत्त्रयं मेलयित्वा जीवः इति उच्यते इति सङ्घः अस्ति। अस्माभिः पूर्वमपि श्लोकः एकः उक्तः आसीत्, भवतां स्मरणे स्यात्। के स्मरन्ति? वदतु। चैतन्यं यद् अधिष्ठानं लिङ्गदेहश्च यः पुनः चिच्छाया लिङ्गदेहस्था तत्सङ्घो जीव उच्यते। यत् अधिष्ठान चैतन्यम लिङ्गदेहः, लिङ्गदेहे अधिष्ठान चैतन्यस्य छाया, एतत्त्रयं त्रयाणां सङ्घः समूहः जीवः इति उच्यते। जीव शब्दस्य परिभाषा तत्र दत्ता अस्ति। जीवः अर्थात् जीवः इत्युक्ते वास्तविकतया पश्यामः चेत् चैतन्यस्य अवभासनम् इति पश्यामः चेत्, प्रतिबिम्बनम् इति पश्यामः चेत्, प्रतिबिम्बनं कस्य? प्रतिबिम्बः कस्य? चैतन्यस्य। अन्ततो गत्वा चैतन्यम् इत्येव प्राप्यते। चैतन्यमेव, एतदेव चैतन्यम् अंतःकरण अध्यास कारणात्। चैतन्यस्य नाम एव किम् अभवत्? जीवः, प्रमाता, ज्ञाता, बोद्धा, प्रबुद्धः इत्यादि रूपेण उच्यते। एतदेव चैतन्यम्। आहत्य जीवः इति स्पष्टम्। जीवः इति कथम् आगतः? यथा रज्जुसर्पः, रज्जुः एव सर्पत्वेन उक्तः, तथैव परमात्मा एव अत्र जीवत्वेन उक्तः। वस्तुतः रज्जुसर्पे यदा सर्पः दृश्यते तदा तस्य सर्पस्य दीर्घता कियती भवति? रज्जुः अस्ति तावती एव। रज्जुतः अधिका दीर्घता लंबाई तस्य न भवति खलु। सर्पस्य स्थौल्यं स्थूलता कियती भवेत्? रज्ज्वायाः स्थौल्यमस्ति तावती एव। रज्जु यावती स्थूला तावान् एव स्थूलः सर्पः भवेत्। सर्पस्य भारः कियान्? रज्ज्वायाः भारः अस्ति तदेव सर्पस्य भारः। अर्थात रज्ज्वां यदि ततः निष्कासयामः तर्हि सर्पः तिष्ठति? नास्ति। रज्ज्वायाः लंबाई कियती अस्ति, दीर्घता कियती अस्ति, स्थूलता कियती अस्ति, आकारः कियान् अस्ति, तस्य बोधः अस्ति। अतः इयं रज्जुः, इयम् इति यः बोधः अस्ति,
इयम् इति बोधः तस्य दीर्घता इत्यादिकं सर्वं स्थौल्यं सर्वं स्वीकृत्य अस्ति। तत्र एव अयं सर्पः, इयम् एव अयम्, अर्थात सर्वनाम शब्दः एव इयम् अथवा अयम्, अयम् इति अयं सर्पः, इयं तस्य इदमांशः एव, इदमांश रूपेण अयं सर्पः इति उच्यते। इदमांश ज्ञानम् अस्ति, परन्तु तस्य विशेष ज्ञानं रज्जुः इति विशेष ज्ञानं नास्ति। तत्र एव सर्पस्य प्रतीतिः अस्ति। यदा रज्जु ज्ञानं भवति तदा सर्पः अस्ति वा इति, कुत्र गतः, तदा सर्पः न तु तत्र पूर्वम् आसीत् न च इदानीं दृश्यते न च अग्रे भविष्यति। यतः सर्पः न आसीत् एव, सर्पस्य प्रतीति मात्रमेव आसीत्, सा प्रतीतिः मिथ्या प्रतीतिः आसीत्। रज्जु सर्प विषये यदि कल्पना स्पष्टा अस्ति तर्हि अत्र जीव विषये अपि कल्पना स्पष्टा भविष्यति। जीवः इत्युक्ते परमात्म अंशः यः अस्ति, परमात्मा एव चैतन्यम् अधिष्ठानं यदस्ति तदेव अत्र जीवः इति उच्यते। अर्थात अंतःकरण कारणात् एव जीवत्वारोपणं परमात्मनि चैतन्ये अभवत्। वास्तविकतया जीवत्वरूपत्वं किमपि, जीवत्वं वा तादृशं किमपि चैतन्ये परमात्मनि नास्ति एव। तत् कथमागतं? तस्मादेव। अतः यदा जीवत्वम् आगच्छति तदानीमेव तस्य भयं, बोधः, बुभुक्षा, तृषा, विषयाः, विषयस्य अपेक्षाः, तदर्थम इच्छाः, इच्छापूर्त्यर्थम कर्माणि, तदर्थम धावनम, तदर्थम प्रयासः, तत्प्राप्य पुनः तस्य उपभोगः, उपभोगद्वारा संस्कारः, सम्यक् असम्यक्त्व सम्यक्त्व इति बोधः, एवं एतत् सर्वमेव तस्य कारणं भवति। अतः एतदेव बोधयितुम् अत्र श्लोके किं वदति, नाहं जीवः परात्मा इति। यदि अहं परमात्मा अस्मि, अहं साक्षात् चैतन्य घनस्वरूपः एव इति ज्ञातः चेत्, एकवारम् एतद् ज्ञातं चेत् निर्भयः भवेत्। अनन्तरं तस्य कुतः भयः? भयमेव नास्ति। द्वितीयात् वै भयं भवति इति श्रुतिः अस्ति। अन्यः कश्चन अस्ति चेत् भयं भवति, कोऽपि नास्ति चेत् किं भयं? किमपि भयं नास्ति। अन्यत् किमपि यत् किमपि वयं भावयामः तत्सर्वं किमस्ति? मिथ्या एव अस्ति। यथा अस्माकं मिथ्या देहं स्वीकृत्य अहमिति भावना, अन्यस्य मिथ्या देहं स्वीकृत्य सः इति भावना। न तु सः अस्ति न च अहम् इति मिथ्या देहरूपः कश्चन अस्ति। यदस्ति तत् परमात्मा मात्रमेव अस्ति। एतदर्थमेव वने साधवः उपविशन्ति, सर्वेपि पशवः अपि आगत्य तत्र उपविशन्ति। यतः तत्र तस्मिन् सा भेदः, सा भावना नास्ति। एतस्मात् कारणात् भावनायाः निर्मितिकारणेन समीपे आगच्छन्ति ये पशवः, ते अपि तथा मुक्ताः भवन्ति। अस्माभिः कथासु एतत् सर्वं श्रूयते स्म। एतमेव अंशम् इदानीम् अन्यानि शास्त्राणि अस्मान् बोधयन्ति। यदा उदाहरणं यथा बृहदारण्यक उपनिषदि उच्यते, बृहदारण्यक भाष्यवार्तिकमस्ति। तत्र वार्तिककार सुरेश्वराचार्यवर्याः सन्ति। तैः उक्तम्, आत्मा कर्त्रादिरूपश्चेत् मा काङ्क्षीः तर्हि मुक्तताम्,
न हि स्वभावो भावानां व्यावर्त्येदौष्णवद्रवेः आत्मा कर्त्रादि रूपश्चेत। यदि आत्मा अहम कर्ता अहम भोक्ता इत्यादि रूपेण अस्ति तर्हि मा कांक्षी तर्हि मुक्ततां तर्हि मोक्षस्य अपेक्षां त्यजतु। कदापि मोक्षः न लभ्यते एव। यदि अहम कर्ता अहम भोक्ता इति चिन्तयित्वा अहम आत्मा एव कर्ता भोक्ता इति चिन्तयति चेत् कर्तृत्वं भोक्तृत्वम् अनात्मनि यावदस्ति ज्ञानमस्ति ज्ञानेन परिहारः संभवति। यदि आत्मा एव कर्ता भोक्ता अस्ति एवं यदि ज्ञानम् अस्ति तर्हि कदापि मोक्षः न संभवति। न हि स्वभावो भावानां भावानाम् अर्थात् पदार्थानां स्वभावः यः भवति तस्य स्वभावस्य परिवर्तनं कदापि न संभवति। उदाहरणं यथा रवेः औष्णवत् उष्णता सूर्ये उष्णता इति सूर्यस्य स्वभावः अस्ति। सूर्यः कदापि अनुष्णः भवितुम् अर्हति। सूर्यः कदापि अनुष्णः भवितुं न अर्हति। यदि कर्तृत्वं भोक्तृत्वम् आत्मनः स्वभावः अस्ति तर्हि कथम् अहम अकर्ता अहम अभोक्ता कदापि न संभवति। न संभवति चेत् मोक्षस्य आवश्यकता एव नास्ति। मोक्षः न संभवति। न संभवति चेत् वृथा किमर्थम् एकघण्टापर्यन्तं सप्ताहे एकदिनं पुनः अभ्यासः एतत् सर्वं पठनं सप्ताहे एकवारं पठनम् अनन्तरं चिन्तनं तद्विषये विचारः का आवश्यकता अस्ति इति। दुःखी यदि भवेदात्मा कस्साक्षी दुःखिनो भवेत् दुःखिनः साक्षिता नास्ति साक्षिणो दुःखिता तथा। दुःखी यदि भवेद आत्मा आत्मा यदि दुःखी भवति अहम सुखी अहम दुःखी इति वयं वदामः खलु। यदि आत्मा सुखी दुःखी अस्ति इति चिन्तयतु तर्हि तस्य साक्षी कः भवेत्। भवान् सुखी भवान् दुःखी इति तस्य साक्षी अहम अस्मि इति भवति खलु। यदि अहम सुखी अहम दुःखी तस्य साक्षी कः अस्ति। यदि साक्षी नास्ति तर्हि अहम सुखी इति कथं वक्तुं शक्यते। यदि साक्षी नास्ति तर्हि अहम सुखी अहम दुःखी इति भवान् कथं वक्तुं शक्नोति। न शक्यते। अतः दुःखी यदि भवेत् आत्मा यदि आत्मा दुःखी भवेत् तर्हि दुःखिनः साक्षी कोऽपि न भवति। परन्तु दुःखिनः साक्षित्वम् अस्ति तस्मात् दुःखिनः साक्षिता नास्ति साक्षिणो दुःखिता तथा। अर्थात यः दुःखी अस्ति तस्य कोऽपि साक्षी नास्ति। दुःखिनः साक्षी नास्ति तो साक्षिणः दुःखिता तथा। यः साक्षी अस्ति तस्य दुःखत्वं कथम्। अर्थात अहम दुःखी अस्मि चेत् मम अन्यः कोऽपि साक्षी अस्ति वा। यदि अन्यः कोऽपि साक्षी नास्ति तर्हि दुःखिनः साक्षित्वं न संभवति साक्षिणः दुःखित्वं न संभवति। यः साक्षी अस्ति अहम साक्षी अस्मि तर्हि अहम दुःखी कथं भवामि। अहम तु दुःखस्य साक्षी अस्मि अहम दुःखी कथं भवामि। स्पष्टम्। नर्ते स्याद्विक्रियां दुःखी साक्षिता का विकारिणः धीविक्रिया सहस्राणां साक्ष्यतोऽहमविक्रियः। न ऋते स्यात् विक्रियां दुःखी विक्रियां ऋते दुःखी न स्यात्। विक्रिया अस्ति विकारः अस्ति तस्मादेव अहं दुःखी सुखी इति उच्यते। यदि विकारः नास्ति विक्रिया नास्ति तर्हि दुःखी अपि न भवति। कथं दुःखी विकार कारणात् एव। धी विक्रिया सहस्राणां नरते स्यात् दुःखी साक्षिता का विकारिणः। विकारिणः साक्षिता कथं भवेत्। यदि अहं विकारी अस्मि तर्हि अहं साक्षी कथं भवामि।
न संभवति। यदि मम विकारस्य साक्षिता अस्ति तर्हि विकारः मत्तः भिन्नम्। वयं तस्यैव साक्षिणः भवितुं शक्नुमः यः अस्मात् पृथक् भवति, ज्ञानस्य विषयः। धी विक्रिया सहस्राणां साक्षतः अहम अविक्रियः। अर्थात सहस्राणाम् इत्युक्ते कति विषयाणां वयं साक्षिणः स्मः। एकैकस्य ज्ञानस्य साक्षी अहम् अस्मि। यस्य ज्ञानं भवति तस्य अहं साक्षी। प्रकोष्ठे किम् अस्ति किम् नास्ति तस्य साक्षी, किं घटति तस्य साक्षी। एवं दिने वर्तमान कति व्यवहाराः सन्ति, सर्वेषां व्यवहाराणाम् अहं साक्षी अस्मि इति। अतः अहं साक्षी अस्मि तर्हि अहं स्वयं विकारयुक्तः अस्मि इति भवितुं शक्यते? नैव शक्यते। अतः अहं निर्विकारी इत्येव। आत्मा स्वयं निर्विकारः इति सिद्धम्। एवं बृहदारण्यकवार्तिके वार्तिककाराः सुरेश्वराचार्याः एतस्मिन् विषये बहु प्रतिपादितवन्तः सन्ति। अत्र किञ्चित् तस्य अवसरः आसीत्, तथा उल्लेखः कृतः। आहत्य सिद्धं किं भवति? इदानीम् अस्माकं जीवने सर्पं दृष्ट्वा यथा पलायनं क्रियते, रज्जुः अस्ति इति ज्ञानं भवति चेत् पुनः पलायनं न संभवति, तथैव आत्मस्वरूपस्य ज्ञानम् अस्माभिः आत्मस्वरूपः ज्ञातः चेत् पुनः अस्माकं जीवने जगतः भयं किमपि न स्यात् इति तात्पर्यमस्ति। अग्रिमपर्याये पुनः चिन्तयामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः स्वामीजी, प्रणाम। ओम धन्यवाद स्वामीजी, प्रणाम। धन्यवाद। धन्यवाद स्वामी। धन्यवाद स्वामी। धन्यवादः स्वामीजी। ओम।